पुनातो पुण्डरीकाख्य पुनातो स्वस्ति न इन्द्रो वृद्धतरावा स्वस्ति नः पूषा विश्ववेदाः स्वस्ति नस्तारिणो अरिष्टानेमिः स्वस्ति नो बृहस्पतिर्दधातु स्वस्ति स्तुया विनाशाख्या पुण्यकल्याण वृद्धिदा विनायक प्रिया नित्यं त्वं च स्वस्ति ब्रुवन्तु नः यौः शान्तिरान्तरिक्षं शान्तिः पृथिवी शान्तिरापः शान्तिरोषधयः शान्तिः वनस्पतयः शान्तिर्विश्वे देवाः शान्ति ब्रह्म शान्तिः सर्वतो शान्तिः शान्तिरेव शान्तिः सामा शान्तिरेधि यतो यतः समीहते ततो नो अभयं कुरु सन्नः कुरु प्रजाभ्यो भयन्नः पशुभ्यः सुखशान्तिर्भवतु श्रीमन्महागणाधिपतये नमः सङ्कल्पः ॐ विष्णुः श्रीमद्भगवतो महापुरुषस्य विष्णुराज्ञया प्रवर्तमानस्य अद्य श्रीब्रह्मणोऽह्नि द्वितीयपरार्धे विष्णुपदे श्रीश्वेतवाराह कल्पे वैवस्वतमन्वन्तरे अष्टाविंशतिमुक्तवाराणसी क्षेत्रे आनन्दवने महाश्मशाने गौरे मुखैरथ्याः पश्चिमे दिग्भागे श्रीकाशी विश्वेश्वर साम्ब सदाशिव सन्निधौ तत्रादौ निर्विघ्नता सिद्ध्यर्थं गणेशाम्बिकयोः ध्यानं स्मरणं च करिष्ये ओम गणानां त्वा गणपतिगो हवामहे प्रियाणां त्वा प्रियपतिगो हवामहे निधीनां त्वा निधिपतिगो हवामहे ओम नमस्ते रुद्रमन्यवहुतो दैनवे नमः बाहुव्यामुदते नमः जाते रुद्रदिवातनो रघोना पापकाशिनी तयान तनुमा सन्तमया गिरिसन्ताभिजाकसीः जाभिखुं गिरिसन्तहते विभगतरुण उतवरोः सुमङ्गलः ये चैनको रुद्रा अवितो श्रिताः ताततो वैखा गुहेडै महेशसौ जो पशुपतिनीलचते गुदे जसल्यानामुखा शिवो नः सुमना भव नमत आयुधाय नातताय दृष्टवे उभाभ्यामुदते नमो बाहुभ्यानो सर्वे गुरीरिकः मानो वीरान् रुद्रभाविनो बधीर्यः विद्वन्तः सदविद्वा हवेशायोपवेतिने पुष्टानां पतये नमो भुवन्ताय विष्णुताय खदीनां पतये नमो मन्त्रिणे वाणिजाय कक्षाणां पतये नमो नम उच्चैर्घोषाय पतीनां पतये नमो नमः कृष्णाय तया धावते सत्त्वानां पतये नमो नमः सामानाय निव्याधिन आव्याधिनीनां पतये नमो नमो निगङ्गिणे ॐ नमः शिवाय उपलब्ध बिल्वपत्राणि समर्पयामि ओखधेः प्रतिमो ददतां पुकपावाधेः प्रसुवरीः अजवा एवासाजितभारेर्भेरुधः पारैष्णवः माल्याधीनि सुगन्धिनि मालत्यादीनि वैभवो मया हितानि पुष्पाणि गृह्णन्तां परमेश्वर पुष्पं पुष्पमालां समर्पयामि सर्वेभ्यो नमस्ते अस्तुतरूपेभ्यः तदस्तु सदाशिवो दासवीरको सर्वगणको सत्ताये आत्मधानि पुराधानि पाशुधानि लोकाधान्याभयधानि अन्मामि कदलीकरसम्भूतं करपूरं च प्रदेवतम् आराधिकमहं पश्चिमे वरदो भावेन शीतलीकरणम् आघाराम्यहं बुद्धिनाशोऽस्तु मित्राणां उदयस्तव मनोरथसिद्धिरस्तु तब से